श्रीः ब्रह्माण्डपुराणोत्तरखण्डान्तर्गतम् ललितोपाख्यानम् श्रीगणेशाय नमः शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये अथ श्रीलिताख्यानम प्रारभ्यते चतुर्भुजे चंद्रकत कुचोन्नते कुंकुमरागशोणे पुण्रेक्षुपकुशुष्पाण हस्ते नमस्ते जगद कथा प्रथम ऋध्यायः श्रीमत्र परसुंदर्ये ललितांबाये नमः अखिलमहि मंडलम् परियतः तो अगस्त्यस्यः कांची नगरे भगवता हयग्रीवेण समागमः अगस्त्यः जगदुद्धारण साधन प्रश्ने हयग्रीवेरनः श्रीललितांबा परिचरियोपदेशः अस्तु नः श्रेयसे नित्यम् वस्तु मामाङ्गमैश्वरम् यतस्तृतीयो विदुषाम् तुरीयम् तत्परम् महः अगस्त्यो नाम देवर्षिर्वेदवेदाङ्गपारगः सर्वसिद्धान्तसारज्ञो ब्रह्मानन्दोदयात्मकः चचाराद्भुतहेतूनि चा तीर्थान्यायतनानि च मुख्याः सर्वाञ्जनपदानपि तेषु तेष्वखिलाञ्जन्तून् अज्ञानतिमिरावृतान् शिष्णोदरपरान् दृष्ट्वा चिन्तयामास तान् प्रती चिरम् चिन्तयमानस्य चरतो वसुधामिमाम् प्राप्तमासीन्महापुण्यम् काञ्चीनगरमद्भुतम् तत्र वारणशैलेन्द्र मे काम्रनिलयम् शिवम् कामाक्षीम् कलिदोषघ्नीमपूजय दथात्मवान् लोकहेतोरथार्द्रस्य चिन्तयानस्य धीमतः चिरकालेन तपसा तोषितो भूजनार्दनः हयग्रीवाम् तनुम् कृत्वा साक्षाच्चिन्मात्रविग्रहाम् शङ्खचक्राक्षबलय पुस्तकोज्ज्वलबाहुकाम् पूरयित्रीम् जगत्कृष्णम् प्रभया देहजातया प्रादुर्बभूव पुरतो मुनेरमिततेजसः तम् दृष्ट्वानन्दभरितः प्रणम्या च मुहुर्मुहुः विनयावनतो भूत्वा स तुष्टावजगत्पतिम् अथोवाच जगन्नाथस्तुष्टोऽस्मि तपसा तव वरम वरय भद्रम ते भविता भूसुरोत्तम पृष्ठो भगवता प्रोवाच द्विजसत्तम यदि तुष्टोसि भगवन्निमे पामरजंतव केनोपाये न मुक्ता स्यु रेतन्मे वक्तुमर्हसि इति पृष्टो द्विजेनाह देव देवो जनार्दनः एशे एव पुरा प्रश्नः शिवे नकथितो मम अयमेव कृताः प्रश्नो ब्रह्मनाचो ततः परम् कृतो दुर्बाससापस्ताद् भवतातु ततः परम् भवत्वीहि सर्वलोकानाम्

गुणहीनो गुणाश्रयः इच्छा बिहारी भूतात्मा प्रधान पुरुषात्मक एवं भूत मे ब्रह्म स्त्रिजगदूपारिण द्विधातमूद्रूप प्रधानपुरुषात्मक मम प्रधानम यद्रूपम् सर्वभूतगुणात्मकम् अपरं यद्गुणातीतं परात्परतरं महत् एकमेवैतयोर्ज्ञात्वा मुच्यते ते उभे किमु तपोभिश्चिरकालोत्थैर्यमैश्च नियमैरपि त्यागैर्दुष्कर्म नाशान्ते मुक्तिराद्य न लभ्यते यदूपम यदुणयुत तद्गुणक्य न लभ्यते अन्यत्सर्व जगद्रूप कर्म भोगपरात्मक कर्मभिर्लभ्यते तच्च तत्यागेना लभ्यते दुष्कस्तु तथस्त्याग सकलरपितापसो अनपायम् च सुगमम् सदसत्कर्मगोचरम् आत्मस्थेन गुणेनैव सतावाप्यसतापि वा आत्मैक्येनैव यज्ञानं सर्वसिद्धिप्रदायकम् वर्णाश्रमविहीनानाम् पापिष्ठानां नृणामपि यद्रूपध्यानमात्रेण दोष्कृतं सुकृतायते येर्चयन्ति परां शक्तिं विदिना विदिनापि वा नते संसारीणो नूनं मुक्ता एव न संशयः शिवोपियाम समाराध्य ध्यान योगबलेन च ईश्वरः सर्वसिद्धीनामर्धनारीश्वरो भवतु अन्येब्जप्रमुखा देवाः सिद्धास्तध्यानवैभवात् तस्मादशेषलोकानाम् त्रिपुराराधनम् विना नस्तो भोगापवर्गौ तु यौगपद्येन कुत्रचित् तस्मान् तस्मान्मन्त्रास्त्रसंयुक्तन्यासपूर्वक्रमेण च तन्मनास्तद्गतप्राणस्तदियाजी तद्गतेः कः तदात्म्यैक्येन कर्माणि कुर्वन्मुक्तिमवाप्स्यति एतद्रहस्यमाख्यातम् सर्वेषाम् हितकाम्यया सन्तुष्टेनैव भवतस्तपसा मुनिसत्तमा। देवाश्च ऋषयः सिद्धा मनुष्याश्च तथेतरे त्वन्मुखाम् भोजतो लब्ध्वा सिद्धिं यान्तु परात्पराम् इति तद्वचनम् श्रुत्वा हयग्रीवस्य शार्ङ्गिणः प्रणिपत्य पुनर्वाक्यमुवाच मधुसूदनम् भगवन्कीदृशं रूपम् भवता यत्पुरोदितम् किम् विहारं किं प्रभावमेतन्मे वक्तुमर्हसि हयग्रीवोवाच एषोऽशभूतो देवर्षिर्हयग्रीवो ममापरः श्रोतुमिच्छामि यद्यत्वं तत्तत्तव वदत्ययम् इत्यादिश्य जगन्नाथो हयग्रीवं तपोनिधिं पुरतः कुम्भजातस्य मुनेरन्तरधीयत ततस्तु विस्मयाविष्टो हृष्टरोमा तपोधनः हयग्रीवेण मुनिना स्वाश्रमं प्रत्यपद्यतो इति श्री ब्रह्मांड पुराणे उत्तर खण्डे संबादे ललितोपाख्याने प्रथमोऽध्यायः